शुक्रदो चैत्रमासे शुक्लपक्षे त्रयोदश्यां शुक्लपक्षे चतुर्दश्यां शुभदिनो वादरस्तु शुभवासरे शुभनक्षत्रे शुभवासरे चतुर्दश्यां शुभदिनो वादरस्तु शुभवासरे लक्ष्मीवासरे भार्गववासरे शुभनक्षत्र शुभयोग शुभकरण एवं विशेष प्रतिष्ठायां अस्यां शुभदिनौ श्रीमान् श्रीवरः अस्य श्रीमान् शिवोत्तरोद्भवस्यात् पालवल्लीगोत्रोद्भवस्य इदास्य नामधेयस्य रमणीयनामधेयस्य धर्मपत्नी समेतस्य देवीकुम्भनामधेयस्याः अस्य दम्पत्योः प्रथमकुमारस्य श्रीनिवासनामधेयस्य धर्मपत्नी समेतस्य भाग्यलक्ष्मीनामधेयस्याः अस्य दम्पत्योः कुमारस्य कुमार्याः भानुप्रकाशनामधेयस्य पुष्पकुमारनामधेयस्य यजमानस्य दम्पत्योः द्वितीयकुमारस्य पुरुषोत्तमनामधेयस्य धर्मपत्नी समेतस्य गौरीनामधेयस्याः अस्य दम्पत्योः प्रथमकुमारस्य सारिकार्तिकेयनामधेयस्य द्वितीयकुमारस्य నందకిషోర్నామధేయस्य యజమానस्य సహ బ్రహ్మాణం చక్కగా మీ ఇష్టదైవాన్ని స్మరిస్తూ నేను చెప్పేటువంటి సంకల్పాన్ని పలకండి మమ అస్మాకం సహ కుటుంబానాం మమ అస్మాకం సహ కుటుంబానాం క్షేమస్థైర్య ధైర్య వీర్య విజయాభయ ఆయురారోగ్య ఐశ్వర్య ఆయుష్య అభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మమ సహ కుటుంబానాం జాతకరీత్యా గోచారరీత్యా అధిదేవతా प्रत्यधिदेवता सहित मम जन्म नक्षत्र पूर्वक आदित्यादि नवग्रह देवी देवता संपूर्ण यो दोषः समजनित तद्दोष परिहार द्वारा आवयोः सकल गंड दुर्दोष परिहारार्थं मम एतदु नूतन गृहप्रवेश मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यंत आनुकूल्यता अत्यंत अतिशय शुभफल अवाप्ति अर्थं मम सह कुटुम्बानां एतदु नूतन स्वगृहे शतवर्ष पर्यन्तं मम सह कुटुम्बानां अखंड आयुरारोग्य ऐश्वर्य आयुष्य अभिवृद्ध्यर्थं स्थल गृह धन कनक वस्तु स्वाहनादि योग्यता फलसिद्ध्यर्थं मम सह कुटुम्बानां एतदु नूतन स्वगृहे शतवर्ष पर्यन्तं वृत्तिरीत्या उद्योगरीत्या व्यापाररीत्या व्यवसायरीत्या पाठि परिश्रमरीत्या स्थलरीत्या गृहरीत्या विद्यारीत्या ज्ञानरीत्या भक्तिरीत्या शक्तिरीत्या आरोग्यरीत्या धर्मरीत्या मम सह कुटुम्बानां शतवर्ष पर्यन्तं अभिवृद्ध्यर्थं धनधान्य समृद्ध्यर्थं मम सह कुटुम्बानां शतवर्ष पर्यन्तं एतदु नूतन स्वगृहे शतवर्ष पर्यन्तं मम सह कुटुम्बानां संपूर्ण आरोग्यता सिद्ध्यर्थं संपूर्ण आयुष्य अभिवृद्ध्यर्थं सुख शांति जीवन आनंददायक जीवन मनःप्रशांत जीवन मनोधैर्य जीवन अन्योन्य दाम्पत्य जीवन अन्योन्य मैत्रीकरण जीवन योग्य